वन्दे संस्कृतमातरं। सर्वेभ्यः सुप्रभातं। स्वस्ति श्री शार्वरी अधिकाश्वयुज बहुल एकादश्याः मङ्गलवासरस्य तदनु 20-द्विसहस्रवर्षस्य अक्टोबर् 13 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाणा। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका जाह्नवी पुलवर्ति। वार्तासम्पादकः श्रीसामलमोहनवर्यः। अद्यतनवार्ताः। करोना निवारकसूचिका निर्माणविषये प्रपञ्चे सर्वत्र स्पर्धारूपेण परिशोधनानि प्रचलन्ति। अत्यधिकाः करोना निवारकसूचिकाः केवलं रक्ते प्रावेशयितुं विनिर्मिताः, किन्तु अमेरिका वैज्ञानिकाः करोना निवारणाय नासिकामार्गात् औषधप्रदानेन अधिकलाभः भविष्यति इति परिशोधनानि कृत्वा औषधनिर्माणम् अकुर्वन्। अधुना एतत् औषधं प्रयोगावस्थायाम् अस्ति इति समाचारः। भारतस्य संविभाजनसमये केचन भारतात् पृथक् रूपेण राज्यं स्वीकृत्य महम्मदीयानाम् आधिक्यकारणात् सः महम्मदीयदेशः इति प्राकटयन्। किन्तु भारते अत्यधिकाः हिन्दवः एव आसन्, तथापि हिन्दूदेशः इति न प्राकटयन्। गतवर्षे पाकिस्तान् बाङ्ग्लादेश् इत्यनयोः विद्यमानाः हिन्दवः भारतं प्रति आगमनार्थम् अवकाशः प्रदत्तः। अतः इदानीं वा भारतं हिन्दूदेशः इव प्राकटयेयुः इत्यनेन सङ्कल्पेन अयोध्यायां ह्यः श्रीमान् महन्त परमहंसदास महोदयः आमरणनिराहारदीक्षां प्रारब्धवान्। ह्यः एम्स् वैद्याः उपराष्ट्रपतिः श्रीमान् वेङ्कय्यनायडु वर्यस्य करोना परीक्षां कृत्वा करोना ऋणात्मकमागते सति महोदयः करोनां जितवान् इति प्राकटयन्। राष्ट्रपतिवर्यः इतः परं यद्यपि आरोग्येन अस्ति, तथापि वैद्यानां सूचनानुगुणं कानिचन दिनानि यावत् गृहे एव विश्रान्तिं स्वीकरिष्यति। मुम्बैमहानगरे ह्यः प्रातः टाटा समूहस्य विद्युत्प्रसारणयन्त्रस्य विफलताकारणेन सर्वत्र विद्युत्प्रसारः स्थगितः आसीत्। एतेन कारणेन रेलयानानि अपि यथास्थानं स्थिताः आसन्। प्रतीक्षमानाः प्रयाणिकाः पादयात्राम् आरभन्त। तदनन्तरं विद्युत्प्रसारणयन्त्रस्य समीकरणम् आरब्धम् इति अधिकारिणः प्रजाभ्यः सूचनाम् अददन्। आन्ध्रप्रदेशस्य राजधानी अमरावती एव भवेत् इति स्थानीयकृषकैः महिलाभिः च सञ्चाल्यमानोद्यमदीक्षाशिबिरस्य ह्यः पर्यन्तं 300 दिनानि सञ्जातानि। अस्मिन् सन्दर्भे तेलुगुदेशं दलस्य अधिनेता नारा लोकेश्, लोकसभासदस्य श्री गल्ला जयदेवः च दीक्षाशिबिरं सन्दर्श्य कृषकेभ्यः न्यायप्राप्तिपर्यन्तं सहकरिष्यावः इति अवोचताम्। तेलङ्गाणायाम् इन्दूर् MLC पदवीनिमित्तं सञ्चालिते उपनिर्वाचने तेलङ्गाणाराष्ट्रसमित्याः श्रीमती कल्वकुण्ट्लकविता भगिनी विजयं प्राप्तवती। कविता भगिनी सेवां कर्तुम् अवकाशं दत्तवतेभ्यः सर्वाभ्यः कामारेड्डी इन्दूर् प्रजाभ्यः धन्यवादान् प्राकटितवती। भाग्यनगरे निरन्तरवृष्टिकारणात् प्राणनष्टनिवारणाय शिथिलभवनेषु संस्थिताः प्रजाः शीघ्रतया भवनानि रिक्तं कुर्युः इति भाग्यनगर बृहन्नगरपालकसंस्थातः शिथिलभवनाधिकारिभ्यः संसूचनाः प्रेषिताः। भाग्यनगरे अतिवृष्टिकारणात् सर्वे अधिकारिणः अप्रमत्तरूपेण भवेयुरिति मन्त्री KTR वर्यः समसूचयत्। आगामिदिनत्रयं यावत् भाग्यनगरे अतिवृष्टेः सम्भावना अस्ति इति वातावरणशाखा प्राकटयत्।
आन्ध्रप्रदेशे तिरुमलश्रीवेङ्कटेश्वरस्य नवरात्रिब्रह्मोत्सवाः आगामिदिनत्रये आरप्स्यन्ते। भक्तानां मध्ये एव ब्रह्मोत्सवान् सञ्चालनाय TTD साध्यासाध्यानि परिशीलयति। करोनाकारणात् केवलं 7,000 भक्तेभ्यः एव एषः अवकाशः प्राप्स्यति इति च समाचारः। इति वार्ताः। अद्यतनसुभाषितम्। सङ्ग्रामेष्वनिवर्तित्वं प्रजानां चैव पालनं शुश्रूषा ब्राह्मणानां च राज्ञां श्रेयस्करं परम्। अर्थात् युद्धेषु विना प्रत्यागमनं, प्रजाः धर्मेण परिपालनं, ब्राह्मणानां संसेवनम् इत्यादयः महाराजानां परमश्रेयस्करविषयाः। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतेन भाषणं भरतवर्षभूषणम्।